अथ पितृस्तोत्रः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान्। अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान्। अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमा
धारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा
द्यावा पृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज
अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान्
योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा
द्यावा पृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽभ्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रीशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज
अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मनवादीनां च नेतारः सूर्याचन्द्रमयोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिव्योऽश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान्
योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मास्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज।